भगवद्गीता श्लोकास् धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकः पाण्डवश्चैव किमकुर्वत सञ्जयात् सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्चैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासः भीमार्जुनसमायुधि युयुधानो विराटस्य द्रुपदस्य महारथः दृष्टकेतुश्चैकितानः काशीराजस्य वीर्यवान् पुरुजित्कुन्तुभोजस्य शैब्यस्य नरपुङ्गवः युधामन्युस्य विक्रान्तः उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेवस्य सर्व एव महारथः कन्तु विशिष्टयेथान्निभोजस्य नायका मम सैन्यस्य सैन्याधान् तान् ब्रवीमि ते भवान् भीष्मस्य कर्णस्य कृपणस्य समितिञ्जयः अश्वत्थामा विकर्णस्य सौमदत्तिष्ठदैव चात् अन्ये च बहवः शूराः मदत्ते व्यक्तजीविता नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु युधामस्ति तभागविताम् भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योजैः शङ्खं दद्मौ प्रदापवान् ततः शङ्खस्य भैरस्य पणवानकगोमुखा सहसैव्यभ्यहन्यन्तु सशब्दस्तु मूलोऽभवत् कन्तु विशिष्टयेतान्निभोजस्तां नायका मम सैन्यसा सैन्याधां तान् ब्रवीमि ते ततः श्वेतैर्युक्ते महतश्यन्तने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदास्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रौ दद्मौ महाशङ्खं भीमकर्मावृकोदरः काश्यस्य परमेश्वासः शिखण्डीं च महारथः दृष्टद्युम्नो विराटस्य सात्यकिश्च पराजितः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवस्य सुकोशमणिपुष्पकौ द्रुपदो द्रौपदेयस्य सर्व एव महारथः सौभद्रस्य महाबाहुः शङ्खौ दद्मौ पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् न शब्दपृथिवीं चैव मूलोदस्तनुवादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते वृत्तसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युता तत्र पश्चात्स्थितान् पादः पितॄनदः पितामहः आचार्यान् मातृलान् भ्रातॄन् तत्रौ शङ्काच्युतान्तरः स्वसुरहृदयश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वस्पन्दपृतानवः कृपया परयाविश्चः विषिदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशिष्यति वेपदृश्च शरीरे मे रोमहर्षस्य जायते गाण्डीवं संशते हस्तात् क्षेना परिद्यते न च श्रेयोनुपस्थातुं भ्रमतीव च मे वचः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहमेत् न काङ्क्षं विजयं कृष्ण न च राज्यं सुखानि च
किं नो राजेन गोविन्द किं भोगैर्जीवितेन वा योषमार्थं के काङ्क्षितं नो राज्यं भोगं सुखानि च किं नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषमर्थे किं काङ्क्षितं नो राज्यं भोगं सुखानि च